न्यग्रोदोदुम्भरो अश्वच्छाणुरान्द्रविशोदनः सहस्रार्धे सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिर्नगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलोर्गुणाभिर्निर्गुणो महान् अधृतस्वधृतस्वाक्ष्या प्राग्वंशो वंशवर्धनः भारवृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजित सर्वसः नियत्कार्यमो यमः सत्यवान् सात्विक सत्यधर्मपरायणः अभिप्राय प्रियार्होर् प्रियकृत्प्रीतिवर्धनः विहाय सघतिर्ज्योतिः सुरचिर्हुतभुग्विभुः रविर्विलोचनः सूर्या सविता रविलोचनः अनन्तो हुतहुद्भोक्ता सुगधो नैकजोग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति न स्वस्ति भृत् स्वस्ति स्वस्ति भृत् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रे विक्रमयोर्जितशासनः शब्दतिः शब्दसः शिशिरः शर्वरीकरः अक्रूरकेशधो दक्षो दक्षिणक्षविणाम्बरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः धीयः सन्तो जीवनापर्यवस्थितः अनन्तरूप अलङ्कश्रेजितमञ्जुर्भयापहः चतुरश्रो गभीरात्मा विदिशोऽदिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जगनो जनजन्मादिर्भीमो भीमपराक्रमः आधारविजयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरातिगः भोद्भवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञभुक्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दनः स्रष्टा गिरीशः पापनाशनः शङ्खवृन्नन्दकी चक्रे शङ्खधन्वादराधरः प्रभाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति गदीशाङ्गे शङ्खे चक्रे च नन्दके श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतो वनमाली गदीशाङ्गे शङ्खे चक्रे च नन्दके श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतो श्रीमाली गदीशाङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतो ॐ नमः इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम धाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने ಏನ್ರಿ ಹೌದ್ರಾ ಅದೇ ಗೊತ್ತಾ ಮನೆ ಗಂಟು